नमः। गणानां त्वा गणपतिकुं हवामहे प्रियाणां त्वा प्रियपतिकुं हवामहे निधीनां त्वा निधिपतिकुं हवामहे पशो मम आहमजानि गर्भधमात्मजासि गर्भधम्म अम्बे अम्बिकें बालिके न मानयति कश्चन ससस्यस्वकः सुभद्रिकां काम्पीलवासिनीं स्त्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनो व्यात्तम् ष्णन्निखाणामुं मयि खाण सर्वलोकं मयि खाण इदं विष्णुविचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुं सुरे स्वाहा। नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु। विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। सर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं विघ्नेशं मधुगन्धलुब्धमधुपाप्यालोलगन्धस्थलम् दन्ताघातविदारितारिरुधिरे सिन्दूरशोभाकरम् वन्दे शैलसुषासुतं गणपतिं सिद्धिप्रदं कामदं सिद्धिप्रदं कामदं। विद्योद्दामसमप्रभां मृगपते स्कन्धस्थितां भीषणां कन्याभिः करबालखेटविलसद्दस्ताभिरासेविताम् हस्तैश्चक्रगदाशिखे च विशिखाश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे दुर्गां त्रिनेत्रां भजे। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे ओ राम मामुद्धर ओ राम मामुद्धर। अपि स्वर्णमयी लंका अपि स्वर्णमयी लंका न मे लक्ष्मण रोचते। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी स्वर्गादपि गरीयसी। मंगलं मिथिला भूमिः मंगलं मिथिला भूमिः मंगलं मैथिलः सदा। मंगलं मैथिली भाषा विद्यापतिः सुमंगलम्। मङ्गलं मैथिली भाषा विद्यापतिः सुमङ्गलम् विद्यापतिः सुमङ्गलम्। स्वर्णिम मिथिला महोत्सव विद्यापति पर्व समारोह में अखन वैदिक मंगलाचरण प्रस्तुत कर रहल छलाह स्वनाम धन्य उदयनाचार्य कर भूमि करियर निवासी डॉक्टर BK Pathak. आब लौकिक।